Mozilla Firefox इत्यस्य spoken tutorial मध्ये स्वागतम्। पाठेस्मिन् वयं पठामः tabbed browsing, storing content offline, blocking pop-ups च। एतत् पाठार्थं वयं Ubuntu 10.0 मध्ये Firefox संस्करणं 7.0 उपयुञ्ज्महे। Mozilla Firefox समानगवेषके भिन्नेषु tab इत्येषु अनेकानि जालपर्णानि आरोपयितुं अनुमतिं करोति। Tabbed browsing इत्यस्य महत्तम लाभ नाम एतत् विभिन्नानां गवेषक गवाक्षाणां आवश्यकतां नाशयति। अतः एव डेस्कटॉप अव्यवस्थातः दूरं भवति। प्रत्येकं टैब गवेषकस्य दृश्यमानं संपूर्णं क्षेत्रं व्याप्नोति। एतत् पुनः पुनः आकारपरिवर्तनस्य स्थितिपरिवर्तनस्य च आवश्यकतां नाशयति। Tabbed browsing tiled window browsing इत्यस्य अपेक्षया स्मृतेः प्रणाली स्रोतानां च न्यूनम् उपयोगं करोति, किन्तु उपयोक्त्रा युगपत् बहुनि टैब्स न उद्घाटनीयानि। चिन्तयतु भवान् कस्मिंश्चित् जालपर्णे अस्ति। अत्र संधानम् अस्ति Firefox for Desktop। एतत् संधानं नूतने टैब मध्ये उद्घाटयितुं शक्यं। तन्निमित्तं संधानं दक्षिणेन नुदतु। कॉन्टेक्स्ट मेनू मध्ये नुदतु ओपन लिंक इन न्यू टैब। लक्षयतु यत् समाने गवाक्षे विद्यमानस्य टैब इत्यस्य दक्षिणतः नूतनं टैब उद्घटति। इत्थं गवाक्षस्य विना पिधानेन स्थानान्तरणेन वा अन्यत् जालपर्णं समाने गवाक्षे उद्घाटयितुं शक्यम्। अन्यथा अपि नूतनं टैब उद्घाटयितुं शक्यम्। तदर्थं नुदतु फाइल न्यू टैब च। एतन्निमित्तं कंट्रोल प्लस टी इति त्वरयितृ कीले स्तः। लक्षयतु यत् यदा भवान् नूतनं टैब उद्घाटयति तदा तत् अनुक्षणं सक्रियं भवति। अधुना URL बार प्रतिगच्छतु, टंकयतु च www.google.com इति। अधुना भवत् समीपे प्रत्येकं भिन्नेन जालपर्णेन सह टैब त्रयमस्ति। अन्यमार्गेण नूतनं टैब उद्घाटयितुं नुदतु प्लस पिञ्जं, यत् विद्यमानस्य टैब इत्यस्य दक्षिणतः अस्ति। वयम् अस्माकं आवश्यकतानुसारं टैब्स व्यवस्थापयितुं शक्नुमः। केवलं टैब नुदतु तथा च मूषकपिञ्जं नुदन्नेव तम् इष्टं स्थानं प्रति नयतु। अधुना मूषकपिञ्जं त्यजतु। अधुना टैब इष्टस्थाने अस्ति। अधुना कतिचन मूलक्रियाः पश्यामः यः Mozilla Firefox मध्ये कर्तुं शक्यः। Google इति सर्च इंजिन स्थापयामः। सर्च बार मध्ये टंकयतु ईमेल विकिपीडिया, मैग्निफाइंग ग्लास नुदतु च, यत् दक्षिणतः अस्ति। संबद्धं विकिपीडिया पर्णम् इति शोधनस्य प्रथम परिणामः अस्ति। एतत् पर्णम् उद्घाटयितुं एतत् संधानं नुदामः। अधुना नुदतु फाइल तथा च सेव पेज एज। डेस्कटॉप उपरि search.html नामना संचिकां रक्षतु। अधुना गवेषक गवाक्षे नूतनं टैब उद्घाटयितुं नुदामः फाइल न्यू टैब च। अधुना अस्माकं रक्षितं पर्णम् अस्मिन् नूतने टैब गवाक्षे उद्घाटयामः। फाइल ओपन फाइल च नुदतु। गवेषयतु, रक्षितसञ्चिकाम् उद्घाटयतु च। URL बार मध्ये भवान् पश्यति यत् तत्र अन्तर्जाल संकेतः नास्ति, अपि तु सङ्गणकस्य स्थानीय संकेतः अस्ति। अधुना अन्तर्जालेन वियुक्ते सति अपि भवान् इदं पर्णं पठितुं शक्नुयात्। पॉपअप्स इति गवाक्षाः सन्ति ये भवतः अनुमतिं विना स्वतः एव आविर्भवन्ति। प्रेफरेंसेस गवाक्षे कंटेंट टैब द्वारा पॉपअप्स, पॉप अंडर्स चेति द्वे अपि नियंत्रयितुं Firefox अनुमतिं करोति। विंडोज मध्ये एतत् ऑप्शंस गवाक्षे स्यात्। उत्सर्गेण पॉपअप ब्लॉकिंग आरभते। एडिट प्रेफरेंसेस च नुदतु। विंडोज उपयोक्तारः टूल्स ऑप्शंस च नुदेयुः। कंटेंट टैब मध्ये ब्लॉक पॉपअप विंडोज इति प्रथम पर्यायः उत्सर्गेण अंकितः अस्ति। नास्ति चेत् एनं पर्यायं अंकयतु। अस्य संवादपिटकस्य पर्यायान् अन्यस्मिन् पाठे चर्चयिष्यामः। क्लोज पिञ्जं नुदतु। अत्र असौ पाठः समाप्यते। अत्र अस्माभिः पठितं संक्षेपेण टैब्ड ब्राउजिंग, स्टोरिंग कंटेंट ऑफलाइन, ब्लॉकिंग पॉपअप्स, व्यापक परीक्षा, नूतनं टैब उद्घाटयतु, गूगल इति सर्च इंजिन करोतु, द हिस्ट्री ऑफ ईमेल शोधयतु, प्रथम परिणामं रक्षतु अपि च तत् नूतने टैब मध्ये वियुक्त प्रलेखत्वेन दर्शयतु, बिंग इति सर्च इंजिन स्थापयतु, पुनः द हिस्ट्री ऑफ ईमेल शोधयतु, हिस्ट्री ऑफ ईमेल एंड रे टॉमलिंसन इति संधानं रक्षतु अपि च तत् वियुक्त प्रलेखत्वेन दर्शयितुं नूतने टैब मध्ये उद्घाटयतु।
अधस्तन संधाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकन ट्यूटोरियल प्रकल्पं संक्षेपयति। यदि भवत् सविधे उत्तमं बैंडविड्थ नास्ति तर्हि अवारोप्य तद्द्रष्टुं शक्यम्। स्पोकन ट्यूटोरियल गणः स्पोकन ट्यूटोरियल्स उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षां उत्तीर्णेभ्यः प्रमाणपत्रं अपि ददाति। अधिकज्ञानार्थं contact@spoken-tutorial.org इत्यत्र संपर्कं करोतु। स्पोकन ट्यूटोरियल इति टॉक टू टीचर प्रकल्पभागः असौ नेशनल मिशन ऑन एजुकेशन थ्रू आईसीटी एमएचआरडी भारत सर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानम् spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठ अनुवादकर्त्री इयं घागनंदिनी आईआईटी मुंबईतः आपृच्छते भवतः दर्शनार्थं संपर्कार्थं च धन्यवादाः।